श्री सर्पस्तोत्रम्। ब्रह्मलोके च ये सर्पा शेषनागपुरोगमाः नमोऽस्तु तेभ्यः सुप्रीता प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पा वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीता प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पा तक्षकप्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीता प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाये स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीता प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पा आस्तिकेन च रक्षिताः नमोऽस्तु तेभ्यः सुप्रीता प्रसन्नाः सन्तु मे सदा। मलये चैव ये सर्पा कार्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीता प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पा वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीता प्रसन्नाः सन्तु मे सदा। समुद्रे चैव ये सर्पा पाताले चैव संस्थिताः नमोऽस्तु तेभ्यः सुप्रीता प्रसन्नाः सन्तु मे सदा। ये सर्पा पर्वताग्रेषु दरीसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीता प्रसन्नाः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पा प्रचरन्ति ये नमोऽस्तु तेभ्यः सुप्रीता प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पा बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीता प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पा अनन्ताद्यामगाविशाः नमोऽस्तु तेभ्यः सुप्रीता प्रसन्नाः सन्तु मे सदा। नागराजस्य देवस्य कवचं सर्वकामदो ऋषिरस्य मगादेवो गायत्री छन्द ईरितः ताराबीजं शिवा शक्तिः क्रोधबीजश्चु कीलकः देवता नागराजस्तु फणामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः अनन्तो मे चिरः पातु कण्ठं सङ्कर्षणस्तथा कर्कोटको नेत्रयुग्मं कपिलः कर्णयुग्मगो वक्षस्थलं नागयक्षगा बाहुकालभुजङ्गमः उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठका मर्माङ्ग अश्वसेनस्तु पादावश्वतरोवतु वासुकी पातु मां प्राच्ये अग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः मगापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतो धस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकादिनायकाः अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलो शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तदा एतानि नवनामानि नागानां च मगात्मना सायङ्काले पठेन्नित्यं प्रातःकाले विशेषतः सन्तानं प्राप्यते नूनं सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत्
सर्पदर्शनकाले वा पूजाकाले च यः पठेत् तस्य विषभयं नास्ति सर्वत्र विजयी भवेत्। ॐ नागराजाय नमः प्रार्थयामि नमस्करोमि। नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि। पार्वत्युवाच भगवन् देवदेवेश लोकानुग्रहकारकः इदानीं श्रोतुमिच्छामि कवचं यत्प्रकाशितं एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदैतत् विधिवद्देव यदि ते वल्लभांस्म्यहम्। ईश्वर उवाच शृणु देवि प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदम् यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति हि त्रिकालम् एककालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ भूतवेतालरक्षोभिः ग्रहैश्चापि न बाध्यते। इदं कवचमज्ञात्वा यो जपेत् गणनायकं न च सिद्धिम् आप्नोति मूढो वर्षशतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानवैः गोपनीयं प्रयत्नेन नाज्येयं यस्य कस्यचित्। तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम् एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः तृष्टुप् विघ्नेशो देवता परिकीर्तिता गम्भीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। ध्यानम् रक्ताम्भोजस्वरूपं लसदरुणसरोजादिरूढं त्रिनेत्रं पाशं चैवाङ्कुशं वा वरदमभयदं बाहुभिर्धारयन्तं शक्त्या युक्तं गजास्यं पृथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूडं सकलभयकरं विघ्नराजं नमामि। गणेशो मे शिरः पातु फालं पातु गजाननगा नेत्रे गणपतिः पातु गजकर्णश्रुती मम कपोलौ गणनाथस्तु घ्राणं गन्धर्वपूजितगा मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कण्ठं पातु मदोत्कटगा स्कन्धौ पातु गजस्कन्धो बाहू मे विघ्ननाशनगा हस्तौ रक्षतु ये रम्भो वक्षः पातु मगाबलगा हृदयं मे गणपतिः उदरं मे मगोदरगा नाभिं गम्भीरहृदयो पृष्ठं पातु सुरप्रियगा कटिं मे विकटः पातु गुह्यं मे गुहपूजितगा ऊरू मे पातु कौमारं जानुनी च गणाधिपगा जङ्घे जयप्रदः पातु
गुल्फौ मे धूर्जटिप्रियग चरणौ दुर्जयः पातु साङ्गं गणनायकग आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतग दक्षिणे पातु सिद्धीशो वामे विद्याधरार्चितग प्राच्यां रक्षतु मां नित्यं चिन्तामणि विनायकग आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः नैऋत्यां सर्वविघ्नेशो पातु नित्यं गणेश्वरग प्रतीच्यां सिद्धितः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धीशो ईशान्यामीशनन्दनग ऊर्ध्वं विनायकः पातु अधोमूषकवागणग दिवागो क्षीरधवलग पातु नित्यं गजाननग रात्रौ पातु गणक्रीडो सन्ध्ययोऽसुरवन्दितग पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रगभूतपिशाचेभ्यो पातु नित्यं गणेश्वरग सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मं चतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुगु धनधान्यगृगान् धारान् पुत्रान् पौत्रान् सखींस्तथा एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजग सिद्धिदं कीर्तिदं देवी प्रपटेन्नियतः शुचिः एककालं द्विकालं वा त्रिकालं वापि भक्तितः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवग यं यं कामयते मर्त्यः सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं षण्मासान्नात्र संशयः मोगनस्तम्भनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरे देवी ग्रहपीठानिवारणो सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते स विघ्नौघैः कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः एकभागो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभम् यो धारयेन्महेशानि न विघ्नैरभिभूयते गणेशकृतयं नाम कवचं सर्वसिद्धितं पठेत्वा पाठयेत्वापि तस्य सिद्धिकरे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च इति श्रीरुद्रयामले पार्वती परमेश्वर संवादे एकाक्षरगणपति कवचं नाम स्तोत्रं सम्पूर्णम्।